अन्वयरचनायाम् अग्रिमः श्लोकः अस्ति। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। अत्र केवलं सन्धिद्वयमस्ति। नो राज्येन, नः राज्येन इति विभागः, विसर्गसन्धिः अस्ति, उकारः अस्ति। भोगैर्जीवितेन इत्यस्य विभागं कुर्मः चेत् भोगैः जीवितेन, विसर्गसन्धिः, रेफः अस्ति अत्र। इदानीम् अत्र वाक्यविश्लेषणं कथं भवति इति पश्यामः। क्रियापदमस्ति काङ्क्षे, न काङ्क्षे, द्विवारं तदेव अध्याहर्तव्यं भवति। पुनः किम् इत्यस्ति, तत्र अस्ति इति क्रियापदम् अध्याहर्तव्यं भवति। तत्रापि प्रयोजनम् अस्ति इति अध्याहर्तव्यं भवति। सम्बोधनमस्ति कृष्ण इति, गोविन्द इत्यपि। कर्तृपदमस्ति अहं, राज्यं, सुखानि च इति। कर्मपदमस्ति विजयम् इति। पुनः केन इत्यत्र राज्येन, भोगैः, जीवितेन वा इति शब्दान् आनयामः। इदानीम् अन्वयरचनां कुर्मः। अत्र वाक्यद्वयमस्ति। प्रथमवाक्ये कृष्ण इति सम्बोधनं, न काङ्क्षे, कर्तृपदम् अहम् इत्येव, अहं न काङ्क्षे। कं न काङ्क्षे, विजयं न काङ्क्षे। किं न काङ्क्षे, राज्यं न काङ्क्षे। पुनः कानि न काङ्क्षे, सुखानि च न काङ्क्षे। अत्र प्रयोजनम् अस्ति इति अस्माभिः अध्याहर्तव्यं। किं प्रयोजनम् अस्ति, अनन्तरं केन किं प्रयोजनम् अस्ति, राज्येन किं प्रयोजनम् अस्ति। पुनः कैः किं प्रयोजनमस्ति, भोगैः किं प्रयोजनम् अस्ति। पुनः केन किं प्रयोजनमस्ति, जीवितेन वा किं प्रयोजनम् अस्ति। एवम् अन्वयरचना भवति। श्लोकस्य तात्पर्यम् एवमस्ति। विषादेन अर्जुनः वदन् अस्ति, हे कृष्ण, अहं विजयं न इच्छामि, राज्यं न इच्छामि, सुखानि अपि न इच्छामि। पुनः सः वदति, हे गोविन्द, अस्माकं राज्येन किं प्रयोजनं, भोगैः, जीवितेन वा किं प्रयोजनम् इति। अग्रिमश्लोकः अस्ति। येषामर्थे काङ्क्षितन्नो राज्यं भोगाः सुखानि च त इमेव स्थिता युद्धे प्राणान् त्यक्त्वा धनानि च। पदविभागः अस्ति। येषाम् अर्थे काङ्क्षितं नः राज्यं भोगाः सुखानि च ते इमे अवस्थिताः युद्धे प्राणान् त्यक्त्वा धनानि च। त इमे इत्यत्र सन्धिः अस्ति, यान्तादेशसन्धिः। विभागं कुर्मः चेत् ते इमे इति भवति। यकारस्य लोपः भवति अत्र। अनन्तरम् इमे अवस्थिताः, इमेवस्थिताः, अत्र पूर्वरूपसन्धिः अस्ति। अवस्थिताः युद्धे इत्यत्र विसर्गसन्धिः अस्ति, विसर्गस्य लोपः भवति। अवस्थिताः युद्धे इति रूपं तिष्ठति। वाक्यविश्लेषणं कुर्मः। अत्र काङ्क्षितम् इति क्तप्रत्ययान्तं रूपमस्ति। एतदेव क्रियापदम् इति गृह्णीमः। अस्ति, सन्ति इति च अध्याहारः अस्माभिः करणीयः भविष्यति। पुनः अवस्थिताः इत्यपि क्तान्तं रूपमस्ति, तत्रापि सन्ति इति अध्याहारः करणीयः। त्यक्त्वा इति
त्वान्तं रूपमपि अस्ति, एतदपि क्रियापदत्वेन चिन्तयामः। ततः प्रथमाविभक्त्यन्तरूपाणि सन्ति राज्यं, भोगाः, सुखानि, ते इमे इत्येतानि। द्वितीयाविभक्त्यन्तानि सन्ति प्राणान्, धनानि इति। किन्निमित्तम् इत्यस्य अधः येषामर्थे इति शब्दम् आनयामः। कुत्र इत्यस्य स्तम्भस्य अधः युद्धे इति शब्दम् आनयामः। अत्र विशेषतया स्मर्तव्यम् अंशद्वयमस्ति। यथा अत्र प्रयोगः अस्ति येषामर्थे राज्यं काङ्क्षितं ते युद्धे उपस्थिताः सन्ति। येषामिति यत् शब्दस्य प्रयोगः अस्ति, ते इत्यत्र तत् शब्दस्य प्रयोगः अस्ति। एवं यत् तत् शब्दाभ्यां तयोः योजनं कृतमस्ति। एवं बहुत्र यत् तत् शब्दाभ्यां विषयद्वयस्य योजनं कर्तुं शक्यते इति प्रथमः विषयः। द्वितीयः विषयः अस्ति ते इमे इति। एषः एकः विशिष्टः प्रयोगः अस्ति। नाम अन्यानि उदाहरणानि पश्यामः इतोपि स्पष्टीकरणार्थं। सोऽयं बालकः उपस्थितः इति एकं वाक्यमस्ति, पुस्तके परिशीलयन्तु। सोऽयं बालकः, कः अर्थः इति चेत् सः बालकः, सः इत्यनेन यः बालकः मम बुद्धौ स्थितः अस्ति, बुद्धिस्थः इति कथ्यते। अतः बुद्धिस्थः बालकः, सोऽयं बालकः उपस्थितः। सोऽहं ब्रवीमि, तथैव ते एते मौनेन स्थितवन्तः। सोऽयं देवः वाञ्छितफलं ददातु। एतेषु सर्वेषु वाक्येषु बुद्धिस्थः एकः एतेन शब्देन उच्यते। सोऽयं देवः वाञ्छितफलं ददातु, सा एषा वार्ता सर्वत्र प्रसृता। एतेषु सर्वेषु विषयेषु बुद्धिस्थः कश्चन विषयः पुनः उक्तः अस्ति। तदर्थम् एवं प्रयोगः क्रियते। एषा संस्कृतस्य काचित् विशिष्टा शैली अस्ति। इदानीम् अन्वयरचनां कुर्मः। काङ्क्षितम् अस्ति इति क्रियापदम् इति गृह्णीमः। किं काङ्क्षितम् अस्ति? राज्यं काङ्क्षितम् अस्ति। पुनः के काङ्क्षिताः सन्ति? भोगाः काङ्क्षिताः सन्ति। पुनः कानि काङ्क्षितानि सन्ति? सुखानि च काङ्क्षितानि सन्ति। पुनः अवस्थिताः सन्ति इति क्रियापदम् अध्याहृत्य अन्वयरचनां कुर्मः। के अवस्थिताः सन्ति? ते इमे अवस्थिताः सन्ति। कुत्र अवस्थिताः सन्ति? युद्धे अवस्थिताः सन्ति। किं कृत्वा अवस्थिताः सन्ति? त्यक्त्वा अवस्थिताः सन्ति। कान् त्यक्त्वा? प्राणान् त्यक्त्वा। पुनः कानि त्यक्त्वा? धनानि च त्यक्त्वा। तात्पर्यम् अर्जुनः वदन्नस्ति येषां निमित्तम् अस्माकं राज्यम् अपेक्षितमासीत्, भोगाः सुखानि वा अपेक्षितानि आसन्, ते एव इदानीम् अस्माकं पुरतः प्राणान् धनानि च त्यक्त्वा युद्धं कर्तुं सन्नद्धाः सन्तः उपस्थिताः सन्ति। अग्रिमश्लोकः। एतान् न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन, अपि त्रैलोक्यराज्यस्य हेतोः किन्नु महीकृते। पदविभागः। एतान् न हन्तुम् इच्छामि घ्नतः अपि मधुसूदन, अपि त्रैलोक्यराज्यस्य हेतोः किं नु महीकृते। सन्धिः अस्ति घ्नतोऽपि इत्यत्र घ्नतः अपि, घ्नतोऽपि विसर्गसन्धिः, गुणः, अनन्तरं पुररूपं भवति। वाक्यविश्लेषणं कुर्मः। क्रिया अस्ति इच्छामि इति,
तुमुन्नन्तमपि तेन सह योजयामः हन्तुम् इच्छामि इति, नकारमपि तत्र योजयामः न हन्तुम् इच्छामि। तथैव द्वितीयवाक्यस्य निमित्तमपि किन्नु हन्तुम् इच्छामि इति क्रियापदम् अध्याहर्तव्यं भवति। सम्बोधनमस्ति मधुसूदन इति, प्रथमविभक्त्यन्तं रूपमस्ति ज्ञतः अहम् इति रूपद्वयं, निमित्तम् इत्यस्य अधः त्रैलोक्यराज्यस्य हेतोः महीकृते इति त्रीणि रूपाणि तत्र लगयामः। अन्वयरचनां कुर्मः। न इच्छामि क्रियापदं, सहजतया तस्य कर्तृपदम् अहम् इत्येव भवति। अहं न इच्छामि। किं कर्तुं न इच्छामि? हन्तुं न इच्छामि। कान् हन्तुं न इच्छामि? एतान् हन्तुं न इच्छामि। कीदृशः अहं? घ्नतः अपि अहम्। कस्य हेतोः? त्रैलोक्यराज्यस्य हेतोः। किं हन्तुम् इच्छामि? कस्य कृते किं नु हन्तुम् इच्छामि? मही कृते किं नु हन्तुम् इच्छामि। तात्पर्यमस्ति, हे मधुसूदन कृष्ण, अहम् एतान् हन्तुं न इच्छामि। अहं प्रहृतः भवामि चेदपि एतान् प्रहर्तुम् अहं न इच्छामि। एतेन त्रयाणां लोकानाम् आधिपत्यं प्राप्येत चेदपि अहं न हन्तुमिच्छामि। एवं सति भूम्याः कृते कथं वा एतान् अहं हन्तुमिच्छेयम्?